इदं सुरूपं तथा वा कलत्रं यशश्चारुचित्र धनं मेरुतुल्यम् मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम् उद्भवः क्षोभणो देवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहः उद्भवः इति उद्गतः भवात् इति उद्भवः। अत्र भवशब्दस्य संसारः प्रपञ्चः इत्यर्थः। भूधातोः अच् प्रत्यये अयं शब्दः जायते। संसारादुद्गतः भवादुद्गतः इत्युक्ते संसारम् अतीत्य वर्तते। यः संसारादुपरि संसारसङ्गं विना वर्तते सः उद्भवः इति शब्देन उच्यते। एवमेव भगवत्स्वरूपं वयं पश्यामः इति तथैव भगवान् अनेन नाम्ना स्तूयते। उद्भवाय नमः। क्षोभणः द्वितीयं नाम। क्षोभं जनयति इति क्षोभणः। क्षोभं नयति क्षोभयामास इति क्षोभणः। क्षुभसञ्चलने इति कश्चन धातुः। तस्मात् धातोः ल्युट् प्रत्यये इत्युक्ते साक्षात् ल्युट् प्रत्ययो न ण्यन्तं कृत्वा ल्युट् प्रत्ययः। तर्हि क्षोभयति इति क्षोभणः। सर्गकाले प्रकृतिं क्षोभयति सृष्ट्युन्मुखीं करोति इति क्षोभणः इति सृष्टिकर्ता भगवान् अनेन नाम्ना स्तूयते। क्षोभणाय नमः इति देवः इति तृतीयं नाम। दीव्यति दिव क्रीडा क्रीडार्थक धातुः। दीव्यति इत्युक्ते क्रीडति इत्यर्थः। सृष्टिस्थिति संहारैः भगवान् क्रीडति इति लोकवत्तु लीलाकैवल्यम् इत्यादि ब्रह्मसूत्रेषु प्रतिपादितं। तद्रीत्या अयं भगवान् दीव्यति इति देवः अथवा द्योतते सर्वत्र प्रकाशते इति देवः। दिवधातोः अच् प्रत्ययः कर्मणि घञ् अथवा वक्तव्यः देवशब्दः लभ्यते। देवाय नमः। ततः परं श्रीगर्भः। श्रीञ् धातोः विप्रत्यये श्रीः इति शब्दो भवति। गृ धातोः भञ् प्रत्यये गर्भः इति शब्दो भवति। श्रीः गर्भे यस्य सः श्रीगर्भः इति बहुव्रीहि समासः। गर्भे इत्युक्ते अन्तः उदरे अन्तः इति वा अर्थः। श्रीः विभूतिः प्रपञ्चरूपा या विभूतिः जगद्रूपा या विभूतिः सा स्वस्य अन्तः सूक्ष्मरूपेण निहितो वर्तते भगवतः इति कृत्वा भगवान् श्रीगर्भः इति शब्देन स्तूयते। श्रीगर्भाय नमः। परमेश्वरः पृधातोः अमच् प्रत्ययः परमः इति लभ्यते। ईश्वरः इत्यत्र ईशधातोः वरच् प्रत्ययः ईश्वरः इति। ईशनशीलः नियमनशीलः संसारनियमनशीलः नियन्त्रणशीलः इत्याद्यर्थः ईश्वर शब्दस्य वर्तते। बहुवारम् अयं शब्दः व्याख्यातः। परमश्चासौ ईश्वरश्च परमेश्वरः। सर्वोत्कृष्टः ईश्वरः इत्यर्थः। सर्वस्य नियन्ता इति सर्वेश्वरः इत्यर्थे परमेश्वरः इति शब्दः। परमेश्वराय नमः। ततः परं करणं। करणम् इत्युक्ते जगदुत्पत्तौ यत् साधकतमम् अतिशयितं साधनं तदेव करणम् इत्युच्यते। दुकृञ्करणे इति धातोः करणार्थे ल्युट् प्रत्ययः। क्रियते अनेन इति करणं। जगद्रूपं दृश्यं क्रियते अनेन इति स्वयमेव भगवान् करणभूतः कर्तृभूतश्च भवति इति प्रसिद्धं। तर्हि अनेनाभिप्रायेण भगवान् स्तूयते। करणाय नमः। अनन्तरं कारणम् इति। वस्तुगत्या करणं नाम कारणविशेषः। कारणम् इति तु सामान्यशब्दः। जगतः उपादानं च भवति निमित्तं च भवति सामान्यतः कारणं भवति इत्यभिप्रायेण कारणशब्दः। अत्रापि कृञ् धातोः ण्यन्तं कृत्वा अनन्तरं कर्तरि ल्युट् प्रत्ययः कर्तव्यः। तर्हि कारयति इति कारणम् इति लभ्यते। कारणाय नमः इति चतुर्थ्यां प्रयोक्तव्यं। कर्ता इति तदनन्तरं नाम। स्वतन्त्रः कर्ता इति पाणिनिराह। जगतः कर्ता चेतनः सृष्टिकर्ता जगतः सर्वज्ञः सर्वशक्तिः भगवान् एक एव भवितुमर्हति इति कृत्वा जगतः सृष्टौ स्वतन्त्रः कारणभूतः कर्ता इत्युच्यते। कृञ् धातोः तृच् प्रत्ययान्तशब्दः कर्ता इति। चतुर्थ्यां कर्त्रे नमः
इति प्रयोक्तव्यम्। अनन्तरं विकर्ता इति विचित्रं करोति इति विकर्ता। भुवनं विचित्रं करोति, न तु एकरूपं करोति। प्राणिनां कर्मफलानुसारेण भगवान् यदा प्रपञ्चं करोति तदा यथा कर्मफलानि विचित्राणि भवन्ति तद्वदेव प्रपञ्चोऽपि विचित्रः क्रियते इति कृत्वा विकरोति, विचित्रं करोति इति विकर्ता भगवान् इत्थं स्तूयते। अत्रापि पूर्ववदेव तृच् प्रत्ययः विकर्त्रे नमः इति चतुर्थ्यां प्रयोगो भवति। अनन्तरं गहन इति गहन ज्ञातुं न शक्यते इति अस्य चेष्टितं ज्ञातुं न शक्यते इति गहनः गाह्यते प्रविश्यते इति वा गहनः दुष्प्रवेशः दुर्ज्ञेयः इत्यर्थः। गाहू विलोडने इति कश्चित् धातुः, तस्मात् धातोः कर्मणि लुट् प्रत्ययः, अर्थश्च पूर्वोक्तरीत्या ज्ञातव्यः। अन्ततो गत्वा भगवान् भगवत्स्वरूपं दुर्ज्ञेयं भवति इति कृत्वा सुलभतया साक्षात्कर्तुम् अशक्यं भवति इत्यभिप्रायेण भगवान् दुर्ज्ञेयः गहनः इत्युच्यते। गूढः इत्यभिप्रायो भवति। गहनाय नमः इति चतुर्थ्यां प्रयोक्तव्यम्। अन्ते गुहः इति नाम। गूह धातोः गूः संवरणे इति धातोः कप्रत्ययः गूहः इति भवति। आवृणोति संवृणोति, स्वकीयं स्वरूपं मायया आवृणोति। स्वकीयया मायया, मायाशक्तिः या वर्तते स्वकीया शक्तिः, तयैव शक्त्या आवरणशक्त्या स्वकीयमेव स्वरूपम् आवृतं क्रियते येन भगवता स भगवान् गुहः इति शब्देन अत्र स्तूयते। गुहाय नमः इति चतुर्थ्यां प्रयोक्तव्यम्।